हरि ओम। सत्यं प्रपत्ये रतं प्रपत्ये अमृतं प्रपत्ये प्रजापते प्रियां तनुवमानातां प्रपत्ये इदमहं पञ्चदशेन वज्रेण द्विषन्तं भ्रातृव्य मम क्रामाणि यान्वेष्टियं य च वयं विष्णभोर्वस्वः इं सत्यं दशः प्रभोवाच अभिद्यवः अविष्मन्तो अकृताच्याः देवाग्नेयादिसंनयोः अग्न आया विवीतये गृणानो हव्यदातये निरोदासस्य बर्हिषि तं त्वा संविदीर्णं गिरः घृतेन बद्धयामसि बृहच्छोचायमिष्यः स नः पुदुष्यवाव्यम् अच्छा देवादिवासते बृहदग्नेषु वीर्यं कीडेन्यो नमस्य स्थिरः तमांसि दर्शतोः सुमग्निरिज्यते वृषा वृषोऽग्निः समिज्यते अश्वो नदे भवाहनः तं हविष्मन्त ईदते वृषणं त्वा वयं वृषानः समिधी नहि अग्नेदीयतं बृहद् अग्निं दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतं समिध्यमानो अदर्वेः अग्निपावः ईद्यनशोचिष्केशस्तमीमहे समिद्धो अग्नो आहुर्देवायक्षिः सद्वरः तन्भिः अव्यवादसी अभिभूतदुपस्थित अग्निं प्रयत्न्यद्वरेः वृणीद्ब्रह्मव्यवाहनं तं वरुण उत मित्रो अग्ने त्वा मद्दन्ति मतिभिर्वसिष्ठाः ते वसु सुशनानि सन्तु योऽयं पात स्वस्तिभिः सदा। ॐ शान्ति शान्ति शान्तिः।